ज्ञानं कर्म च कर्ता च त्रिविधा गुणभेदतः प्रोच्यते गुणसंख्याने यथावच्छृणुतान्यपि। ज्ञानं कर्म च कर्ता च त्रिधा एव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणु तानि अपि। ज्ञानं कर्म च कर्ता च ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः त्रिदैव गुणभेदतः प्रोच्यते गुणसंख्याने प्रोच्यते गुणसंख्याने यथावच्छृणुतान्यपि यथावच्छृणुतान्यपि। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावच्छृणुतान्यपि प्रोच्यते गुणसंख्याने यथावच्छृणुतान्यपि। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावच्छृणुतान्यपि। ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावच्छृणुतान्यपि।